अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवः। यज्ञाद्भवति पर्जन्यः यज्ञः कर्मसमुद्भवः। अन्नाद्भवन्ति भूतानि। अन्नाद्भवन्ति भूतानि। पर्जन्यादन्नसम्भवः। पर्जन्यादन्नसम्भवः। यज्ञाद्भवति पर्जन्यः। यज्ञाद्भवति पर्जन्यः। यज्ञकर्मसमुद्भवः। यज्ञकर्मसमुद्भवः। अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवः। अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवः। यज्ञाद्भवति पर्जन्यः यज्ञः कर्मसमुद्भवः। यज्ञाद्भवति पर्जन्यः यज्ञः कर्मसमुद्भवः। अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवः। यज्ञाद्भवति पर्जन्यः यज्ञकर्मसमुद्भवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। कर्म ब्रह्मोद्भवं विद्धि। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम्। ब्रह्माक्षरसमुद्भवम्। तस्मात् सर्वगतं ब्रह्म। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। नित्यं यज्ञे प्रतिष्ठितम्। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम्। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। ಶ್ಲೋಕಾರ್ಥ. ಪ್ರಾಣಿಗಳು ಅನ್ನದಿಂದ ಹುಟ್ಟುತ್ತವೆ, ಮಳೆಯಿಂದ ಆಹಾರವು ಬೆಳೆಯುತ್ತದೆ, ಯಜ್ಞದಿಂದ ಮಳೆಯಾಗುವುದು, ಕರ್ಮದಿಂದ ಯಜ್ಞ ಉಂಟಾಗುವುದು. ಕರ್ಮವು ಸೃಷ್ಟಿಕರ್ತನಾದ ಬ್ರಹ್ಮನಿಂದ ಬಂದಿದೆ. ಬ್ರಹ್ಮವು ಅಕ್ಷರ ಎಂಬುದನ್ನು ತಿಳಿಯಬೇಕು. ಆದ್ದರಿಂದ ಸರ್ವವ್ಯಾಪಿಯಾದ ಬ್ರಹ್ಮನು ನಿತ್ಯವೂ ಯಜ್ಞದಲ್ಲಿ ನೆಲೆಸಿರುವನು.